ओम श्री गुरुभ्यो नमः। हरि ओम। प्रारभोभ्यः दूतम् इव वाचं इष्येः उपस्थिरे श्वेतारीं धेनुम् ईळेः ये वातज्योताः तरणिभिः एवैः परिद्यां सद्यः अपसाः बभूवुः यदा अरम् अक्रन् रभवाः पितृभ्यां परिविष्टिवेशना दंसनाभिः आत इत देवानाम् उपसख्यम् आयन् धीरा सह पुष्टिम् अवहन् मनाजैः पुनः ये चक्रुः पितरा जुबाना सना यूपा इव झरणाशयाना ते वाजाः वे भार्भुः इन्द्रवन्तः मधुप्सरसः नः अवन्तो यज्ञम् यत् संवत्सं रभवाः गाम् अरक्षन् यत् संवत्सं रभवाः माः अपिंशन् यत् संवत्सम् अभारन् भासाः अस्याः ताभिः शमीभिः अमृता त्वम् आशुः ज्येष्ठः आह चमसाद्वाकर इति कनीयान् त्रीन् कृणवाम इति आह कनिष्ठः आह चतुराः कर इति त्वष्टारभवः तत् पनगत् वचाः वः सत्यम् ऊचुः नराः एव हि चक्रुः अनुस्वधां रभवाः जग्मुः एतां वे भ्राजमानान् चमसान् अह इव अवेन त्वष्टा चतुराः चतुष्वान् द्वादश द्यून् यत् अगोह्यस्य आतिथ्ये रणन् रभवाः ससन्ताः स्वक्षेत्र अकृण्वन् अनागन्त सिन्धून् धन्वा अतिष्ठन् ओषाधीः निम्नम् आपाः प्रथम ये चक्रुः सुव्रतं नरे स्थां ये धेनुं विश्वजिवं विश्वरूपां ते आतक्षन्तु रभवाः रयिं नः सुअपासः सन्तु सुहस्ताः अपाः हि येषाम् अजोषन्त देवाः अभिकृत्वा मनसा दीध्यानाः वाजाः देवानाम् अभवत् सुकर्मा इन्द्रस्य भुक्षाः वरुणस्य वेभा ये हरिगिति मेधरा उक्था मदन्तः इन्द्राज चक्रुः सुयुजाजे अश्वा ते राजः पोषं द्रवीणानि अस्मेगिति धत्त रभवः क्षेमयन्ताः न मित्रम् इदा अह्नाः पीतिम् उत वः मदं धुः न ऋते श्रान्तस्य सख्याज देवाः ते नूनम् अस्मेगिति रभवः वसूनि तृतीये अस्मिन् सवाने दधात रभुः वे वाजाः इन्द्राः नः अच्छा इमं यज्ञं रत्नधेजा उपाजात इदा हि वः धिषणा देवी अह्नाम् अधात् पीतिं सम्मदाः अग्मत वः इदानासाः जन्मानः वाजरत्नाः उत ऋतुभिः रभवः मादरध्वं संवः मदाः अग्मत सम्पुरं धिः सुवीराम् अस्मेगिति रजिम् ईरगिध्वम् अजं वः यज्ञः रभवः अकारीयम् मनुष्वत् प्रदिवाः दधिध्वे प्रवः अच्छ जुजुषानासाः अस्थुः अभूत विश्वे अग्र्या उत वाजाः अभूत उङ्गिति वः विधते रत्नधेजम् इदा नरः दाशुषे मर्त्या आज पिबत वाजाः रभवः ददे वः मही तृतीयं सवानं मदा आज वाजाः जात उपानहार भुक्षाः महः नरः द्रवेण सह गृणानाः आवः पीतराः अभिपित्वे अह्नाम् इमाः अस्तं नवस्वाः इव ग्मन् आनपातः शवसः जातन उपा इमं यज्ञं नमसा हूजमानाः स जोषासः सूरजः यस्य च स्थमध्वाः पात रत्नधाः इन्द्रवन्तः स जोषाः इन्द्रवरुणेन सोमं स जोषाः पाहि गिरवणः मरुतभिः अग्रे पाभिः ऋतुपाभिः स जोषाः ग्नाः पत्नीभिः रत्नधाभिः स जोषाः स जोषासः आदित्यैः मादगध्वं स जोषासः रभवः पर्वतेभिः स जोषासः दैव्येन सवित्रा स जोषासः सिन्धुभिः रत्नधेभिः ये अश्विना ये पितरा ये ऊति धेनुं ततक्षुः रभवाः ये अश्वा ये अंसत्रा ये रथक रोदासीगिति ये वेभाः नराः अपत्यानि चक्रुः ये गोमन्तं वाजवन्तं सुवीरं वजं धत्थ वसुमन्तं परोक्षं ते अग्रे पाः रभवः मन्दसानाः अस्मेगिति धत्त ये च रातिं गृह्णन्ति न अप अभूत न वः अतीतशाम अनीः शस्ताः रभवः यज्ञे अस्मिन् सम इन्द्रेण मदथ सम मरुतभिः सम राजभिः रत्नधेजाज देवाः इह उपायात शवसः नपातः सौधन्वनाः रभवः मा अपाभूत अस्मिन् हि वः सवाने रत्नधेजम् गमन्तो इन्द्रम् अनु वः मदासः
आ अगन्नर्भूणाम् इह रत्नध्येयम् अभूत सोमस्य सोतस्य पीतिः सुकृत्यजा यत् अपस्यजा च एकं चक्र चमसं चतुर्धा वि अकृणोत चमसं चतुर्धा सखे वि शिक्षा इति अब्रवीत अथ ऐत वाजाः अमृतस्य पन्थां गणं देवानां रभवः हस्ताः किं मदाः स्वित् चमसः एषः आसायं काव्येन चतुराः विचक्र अथ सुनुद्धं सवानं मदाज पातर्भवः मधुनः सौम्यस्य शच्या अकर्त पितरा युवा आना शच्या अकर्त चमसं देवपानं शच्या हरि इति धनुत्तरौ अतष्ट इन्द्र बाहौ रभवः वाजरत्नाः यः वः सुनोति अभिपित्वे अह्नां तीव्रं वाजासः सवानं मदाज तस्मै रजं रभवः सर्ववीरम् आतक्षत वृषणः मन्दसानाः प्रातरिति सुतम् अपिबः हरि अश्वमाध्यन्दिनं सवानं केवलं तेः संरभभिः पिबस्व रत्नध्येभिः सखीन् यान् इन्द्र चकृषे सुकृत्या ये देवासाः अभावत सुकृत्या शेनाः इव इत अधि दिवि निषेद ते रत्नं धात शवसः नपातः सौधन्वनाः अभावत अमृता आसः यत् तृतीयं सवानं रत्नध्येयम् अक्रीडुद्धुं अपस्यासु हस्ताः तत् रभवः परिसिक्तं वः एतत् सम्मदेभिः इन्द्रियेभिः पिबद्धम् उक्थ्याः रथाः त्रिचक्रः परिवर्तते रजाः महत् तत् वः देव्यस्य प्रवाचानं द्यां रभवः पृथिवीं यत् च पुष्याथ चेतासः अभिह्वरन्तं मनासः परिधिरा तान् उङ्गिति नु अस्य सवानस्य पीतरे आवः वाजाः रभवः वेदरामसि तत् वः वाजाः रभवः स्वप्रवाचनं देवेशो वेभः अभवत् महेत्वनं जिव्री इति यत् सन्ता पितरा आसना जुरा पुनः युवा आना चरथा आजा तक्षाथ एकं विचक्र चमसं चतुः वजं निःचरमाणः गाम् अरणीत धीतिभिः अथ देवेषु अमृता त्वम् आनश सृष्टि वाजाः रभवः तत् वः उक्थ्यं प्रभुतः रजिः प्रथमश्रावः तमः वाज श्रुता सहायम् अधीजनन् नराः विभक्तष्टः विदुधेषु प्रवाच्याः यं देवासः अवथ सः विचर्षणिः सः वाजी अरवा सः ऋषिः वतस्सरा सः शूराः अस्ता प्रतानासो दुस्तराः सः राजः पोषं सः सुवीर्यं ददेजं वाजाः वेभवाः यम् आवीशुः श्रेष्ठं वः पेशाः अधीधायी दर्शतं स्तोमाः वाजाः रभवः तं जुजुष्टन धीरा आसः हि स्थकवराः विपहचिताः तान् वः येना ब्रह्मणा आवेदरामसि योजम् अस्मभ्यं दृढणाभ्यः परि विद्वांसाः विश्वा नर्याणि भोजना द्युमन्तं वाजं वृषशुष्मम् उत्तमम् आनहारयं रभवः तक्षत आवजाः यः प्रजां यः रजिं नराणाः यः श्रवाः वीरवात् तक्षत नः येन भजं चतुरेम अति अन्यान् तं वाजं चित्रं रभवः ददनः उपनः वाजाः अध्वरं रभुक्षाः देवाः यात पथेभिः देवयानैः यथा यज्ञं मनुषः विक्षु आसो दधिध्वे रण्वाः दिनेषु अह्नां ते वः हृदे मनासे सन्तो यज्ञाः जुष्टा आसः अद्य कृतनिर्णिजः गुः प्रवः असुतासाः हरयन्त पूर्णाः कृत्वे दक्षा आज हर्षयन्त पीताः त्रि उदाजं देवहीतं यथा आवः स्तोमाः वाजाः रभुक्षणः ददेवः जुह्वे मनुष्वत् उपारासो विक्षो युष्मे इति स च बृहत् दिवेषु सोमं पीवाः अश्वाः शुचितराथाः हि भूत अजाः क्षिप्राः वाजिनः निष्काः इन्द्रस्य सूनो इति शबसः नपातः अनूवः चेति अग्र्यं मदा आज प्रभुं रभुक्षणः रजिं वाजे वाजिन्नत्तामं युजम् इन्द्रस्वन्तं हवामहे सदा सातामम् अश्विनं सः इत रभवः यम् अवाथ योजम् इन्द्राः च मर्त्यं सः धीभिः अस्तु सनीता मेध सा आता सः अरवाता वीनः वाजाः रभुक्षणः पथः चितन यष्टावे अस्मभ्यं सूरजः स्तुताः विश्वाः आशाः तरीषणि तं नः वाजाः रभुक्षणः इन्द्र नासत्या रजिं सम् अश्वं दर्शनेभ्यः पुरोषस्तमखत्ताजे तोगिति हि वां दात्रा सन्ति पूर्वा या पौरभ्यः त्रसदस्योः नितोषे क्षेत्र सां दचचुः रवरा सां घनं दस्योभ्यः अभिभूतिम् उग्रं
उत वाजनं वरुणे सिद्ध्वानं दधे कराम् उङ्गिति ददचुः विश्वा कृष्टिं रजिप्यं शेनं भृता सुं आशुं चरकृत्यं अर्यः नृपतिं न शूरं यं सीम् अनु प्रवता इव द्रवन्तं विश्वाः पूरुः मदाति हर्षमाणः पटधिः गृध्यन्तं मेधयुं न शूरं रथ त्वरं वातं इव ध्रजन्तं यः स्म आरुन्धानः गद्ध्या समत् सो सनुत्तरः चराति गोषो गच्छन् आविरोजीकः विदथा निचिक्यात् तिरः अरतिं परि आपाः आजोः उत स्म येनं वस्त्रमथिं न ताडुम् अनुक्रोशन्ति क्षितराः भरेषु नीचा अजमानं जसूरिं न श्येनं श्रवाः च अच्छा पशुमत् च यूथम् उत स्म आसो प्रथमः सरिष्यन् निवेवेति श्रेणिभिः रथानां स्रजं कृण्वानः जन्याः न शुभा रेणुं रेरिहत किरणं तदश्वान् उत स्यः वाजी सहोरिः रतवा शुश्रूषमाणः तन्वा समर्ये तुरं यतीषु तुरयन् रजिप्यः अधिब्रुवोः किरतेः रेणुं रञ्जन् उत स्म अस्य तन्युतोः ईवाद्योः रघायतः अपि युजाः भगन्तेः यदा सहस्रम् अभीसीम् अजोधीत् दुःवर्तोः स्म भवति भीमः रञ्जन् पणयन्ति जनाः ज्योतिं कृष्टे प्रहा अभिभूतिम् आशोः उत इयम् आहुः समिथे वियन्ताः परा आदधे कराः असरत् सहस्रैः आदधे कराः शवासा पञ्चकृष्टीः सूर्याः इव ज्योतिषा अपः ततान सहस्रसाः शतसाः वाजी अरवा प्रणक्तो मध्वा आसम् इमा वचांसि आशुं दधे क्रान्तं उङ्गिति नो स्तवाम दिवः पृथिव्याः उत चर्किराम उच्छन्ति माम् उटजाः सोदयन्तो अति विश्वानि दुःहितानि परशन् महः चरकर्मी अरवातः कृतो प्राह दधे क्रावणाः परोवारस्य वृष्णाः यं पौरोभ्यः दिदिवांसं न अग्निं ददथोः मित्रावरुणः ततोरिं यः अश्वस्य दधे क्रावणाः अकारीत समिद्धे अग्नौ उटजाः विपुष्टौ अनागसं तम् अदितिः क्रीडोतु सः मित्रेण वरुणेन स जोषाः दधे क्रावणाः इषः ऊर्जः महः यत् अमन्महि मरुतां नाम भद्रं स्वस्तजे वरुणं मित्रम् अग्निं हवामहे इन्द्रं वज्रबाहुम् इन्द्रम् इव इत उभजे विह्वगन्तेः बुत ईराणाः यज्ञम् उपप्रगन्ताः दधे क्राम् उङ्गिति सूदानं मर्त्याः ददथोः मित्रावरुणः नः अश्वं दधे क्रावणाः अकारिषं जिष्णोः अश्वस्य वाजिनः सुरभिनः मुखा आकरत् प्रणः आजोंषि तारिषत् दधे क्रावणाः इत उङ्गिति नो चर्किराम विश्वाः इत माम् उषसाः सोदयन्तु अपाम् अग्नेः उषसाः सूर्यस्य बृहस्पतेः आङ्गिरसस्य जिष्णोः सत्वा भरेषः गो इषः दुवण्य सत श्रवस्यात् इषः उषसाः तुरण्य सत सत्यः द्रवः द्रवरः पतङ्गरः तथे क्रावा इषम् ऊर्जं स्वाहा जनत् उत स्म अस्य द्रवातः तुरण्यतः पर्णं न वेः अनुवाति गर्धिनः शेनस्य इव धजातः अङ्कसं परि तथे क्रावणाः सह ऊर्जा तरित्रतः उत स्यः वाजी क्षिपणिं तुरण्यति ग्रीवायां बद्धः अपि कक्षे आसनि कृतं दधे क्राः अनु संतवीत्वत पथाम् अङ्कांसि अनु आपणि फणत् हंसः शुचि सत वसोः अन्तरिक्ष सत होता वेदि सत अतिथिः दुरोण सत सत वर सत रत सत व्योम सत अपजाः गोजाः रतजाः अद्रिजाः रतम् इंद्र कः वां वरुणः सुम्नम् आप स्तोमाः हविष्मान् अमृताः न होता यः वां हृदि क्रतुमान् अस्मत् उक्तः पस्पर्शात् इन्द्रावरुणः नमस्वान् इन्द्राः यः वरुणा चक्रे आपेगिति देवौ मर्ताः सख्याजा प्रगस्वान् सह हन्ति वृत्रासं इथेषु शत्रून् अवाहभिः वा महद्भिः सह प्रशृण्वेः इन्द्राः रत्नं वरुणाधेष्ठा इत्था नृभ्यः शशमानेभ्यः ता यदि सखा आजा सख्याजा सोमैः सुतेभिः स्वप्रगसा मादरयीते इति इन्द्राजुवं वरुणः तिज्यम् अस्मिन् ओजिष्ठम् उग्रः निवधिष्ठं वज्रं यः नः दुः एवाः व्रकतिः तभीतिः तस्मिन् मिमाथाम् अभिभूति ओजाः भूतम् अस्याः धिरः प्रेतारा वृडभा इव धेनोः सा नः दुहीयत रवासा इव गत्वी सहस्रधारा परासा मही गौः
तोके हिते तनाजे उर्वरा आसु सूराः दृशि एके वृषणः च पुंस्ये इन्द्रा नः अत्र वरुणा स्यातहम् अवाहभिषेदस्मा परितक्म्यायाम् युवाम् इतो हि अवासे पूर्व्याज परिप्रभूति इति प्रभूति गो इषः स्वापि इति सुपापि वृणीमहे सख्याज प्रजाज शूरा मंहिष्ठा पितरा इव शम्भुगिति शम्भु ताः वहं धिराः अवासे वाजयन्ति इहि आजिं न जग्मुः जुवयोः सुदानो गिति सुदानो सृजे न गावाः उपासोमम् अस्थुः इन्द्रं गिराः वरुणं मेहे मनीषाः इमाः इन्द्रं वरुणं मेहे मनीषाः अग्मन् उपाद्रवीणम् इच्छमानाः उपाजीम् अस्थुः जोष्टाराः इव वस्वाः रघ्वीः इव श्रवासः भिक्षामाणाः अश्वस्यात्मना रथ्यस्य पुष्टेः नित्यस्य राजः पताजः स्याम ता चक्राणौ ऊतेभिः नव्यासीभिः अस्मात्रा राजाः नियुताः सतन्ताः आनः बृहन्ताः बृहतीभिः ऊती इन्द्रा जातं वरुणवाज सातौ यत् दिद्यवाः प्रतानासो प्रक्रीडान् तस्य वां स्याम सनिताराः आजेः मम द्विता राष्ट्रं क्षत्रियस्य विश्व आयोः विश्वे अमृताः यथा नः कर्तुं सतन्तेः वरुणस्य देवाः राजा मे कृष्टेः उपमस्य वव्रेः अहं राजा वरुणः मह्यं तानि सूर्यानि प्रथमा धारयन्त अहम् इन्द्राः वरुणः ते इति महे त्वा उर्वी इति गभीरे इति रजासि इति सुमेके इति सुमेके त्वष्टा इव विश्वा भुवनानि विद्वान् सम् ऐर्यं रोदासि इति धारयं च अहम् अपः अपिन्वम् उक्षमाणाः धारयं दिवं सदाने ऋतस्य ऋतेन पुत्रः अदितेः ऋतवा उत त्रेधातो पृथगत् विभूम मां नराः अश्वाः वाजयन्तः मां मृताः समरणे हवन्तेः कृणोमि आजिं मघवा अहम् इन्द्राः इयर्मि रेडुम् अभिभूति ओजाः अहं ता विश्वा शकरं नकीः महादैव्यं सहाः वरतेः अप्रातितं यत् महासोम आसः मम दन् यत् उक्था उभेगिति भजेते इति रजासि इति अपारे इति विदुः तेः विश्वा भुवनानि तस्य ता प्रब्रवीवेशः त्वं विषये जघन्वान् त्वं व्रतान् अरिणाः इन्द्रसिन्धून् ते आसन् सप्त ऋषाजः दौः गहे बध्यमाने ते अगजन्त त्रिसदस्यम् अस्याः इन्द्रं न वृत्र तुरम् अर्ध देवम् शत हव्येभिः इन्द्रावरुणः अथ राजानं त्रिसदस्यम् अस्याः वृत्र हनं ददतं सवांसाः मदेम हव्येन देवाः जवासेन गावाः तां धेनुम् इन्द्रावरुणः जुवं नः विश्वाः आधत्तम् अनाप स्फुरन्ति कः उङ्गिजे श्रवत् कतमः यज्ञानां वन्दारो देवः कतमः दुषातेः कस्य इमां देवीम् अमृतेषु प्रेष्ठां हृदि श्रेषाम स्तुतिं हव्यां कः मृणाति कतमः आगामिष्ठः देवानाम् उङ्गिति कतमः शम्भाविष्ठः रथं कम् आहो द्रवत् अश्वम् आशुं यं सूर्यस्य दुहिता अवृणीत मक्षु हि स्म गच्छतः इवातः द्यून इन्द्राः न शक्तिं परितक्म्यायां दिवः जाता दिव्या सुपर्णा कया शचीनां भवचः शतिष्ठा का वाम्भूत उपमातिः कया नः अश्विनः गमचः होजमान कः वाहं महः चित् त्यजासः अभीके वृष्यतं माध्वी इति दस्राः नः ऊति पुरोवाहं रथाः परिनक्षति त्याम् आगत समुद्रात् अभिवर्तात् वां मध्वा माध्वी इति मधु वां पृषागन् यत् सिंह वां वृक्षाः भुरजन्त पक्वाः सिन्धोः ह वां रसजा सिञ्चत् अश्वान् घृणावजाः अरुषासाः परिग्मन् तत् उङ्गिति सो वां अजिरं चेति यानं येन पति इति भवचः सूर्याजाः इह इह यत् वां समनापपृक्षे सा इयम् अस्मेगिति सुमतिः वाजरत्नः पुरुष्यतं जरितारं युवं ह श्रुतः कामाः नासत्याः जुभद्रिक पृथ्वद्रजम् अश्विनः संगातिं गोः यः सूर्यां वहाति बन्धुरयुः गिरवाहसं परोत्तमं वसोऽयं युवं श्रियं अश्विनः देवता तां दिवाः नपाताः वनसः शचीभिः युवोः वपुः अभिपृक्षाः सचन्तेः वहन्ति यत् ककुहासाः रथे वां कः वां अद्य करतेः
प्रातः ऊतजे वः सुत पेजाज वा अर्कैः ऋतस्य वः मनुषे पूर्व्याज नमः ये मानः अश्विनः आपवर्तत हिरण्यरेण पुरभो इति पुरभोरथेन इमं यज्ञं नासत्यः उपायातं पिब आचः इत मधुनः सौम्यस्य दधातः रत्नं विधते जनाज आनः जातं दिवः अच्छा पृथिव्याः हिरण्यरेण सुव्रतार्थेन मावहम् अन्ये नियमन् देवयन्ताः संयत ददे नाभिः पूर्व्यावहम् नो नः रजं पुरवीरं बृहन्तं दस्रामिमाथाम् उभयेषु अस्मेगिति नराः यत् वाम् अश्विनः स्तोमम् आवन् सदा स्तोतिम् आद मेढासाः अग्मन् एषः स्यः भानुः उत ईर्ति युज्यते रथाः परे स्म दिवः अस्य सानावि प्रक्षासाः अस्मिन् मिथुनाः अधित्रजाः धृतिः तुरीयाः मधूनः वीरप्स्यतेः उत वाहं प्रक्षासाः मधुमन्तः ईरतेः रथाः अश्वासः उडजाः विपुष्टिषो अप ऊर्णवन्ताः तमाः आपरिवृतं स्वाहा न शुक्रं तन्वन्ताः आरजाः मध्वाः पिबतं मधुपेभिः आसाभिः उत प्रियं मधुने गुञ्जाथा अमृथम् आवर्तडिं मधुना जिन्वचः पचः धृतिं वहेथे इति मधुमन्तम् अश्विनः हंसासाः ये वाहं मधुमन्तः अश्रथाः हिरण्यपर्णाः उहुवाः बुधाः उदाप्रताः मन्दिनाः निस्पृशाः मध्वाः न मक्षाः सवानानि गच्छतः अध्वरासाः मधुमन्तः अग्निराः उस्राः धरन्तेः प्रतिवस्तोः अश्विना यत् निक्तहस्तः तरणीः विचक्षणः सोमं सुसाव मधुमन्तम् अद्रिधिः आके निपासाः अहभिः दविद्गतः सूराः चित् अश्वान् जगुजानः ईयतेः विश्वान् अनुस्वधरा चेतसः पसः प्रवाहम् अवोचम् अश्विनः धिरं धाः रथाः सुअश्वाः अजराः जः अस्ति येन सद्यः परिरजांसि यातः हविष्मन्तं तरणिं भोजम् अच्छा अग्रं पिब मधूनां सुतं वाजो इति दिविष्टिषो त्वं हि पूर्वपाः असि शतेन नः अभिष्टिभिः निगित्वा न इन्द्रसारचिः वाजो इति सुतस्य त्रम्पतम् आवहं सहस्रं हराजः इन्द्रावाजो इति अभिप्रजाः वहन्तो सोमपीतरे अर्चं हिरण्यबन्धुरम् इन्द्रावाजो इति सुअध्वरम् आहि स्थाताः दिवे स्पृशं रथेन पृथुपाजासादाश्वांसम् उपागच्छतम् इन्द्रावाजो इति इह आगतम् इन्द्रावाजो इति अजं सुतः तं देवेभिः सज्जोषसा पिबातं दाशुषाः गृहे इह प्रयाणम् अस्तु वाहम् इन्द्रावाजो इति विमोचनम् इह वाहं सोमपीतरे वाजो इति शुक्रः अयामीतेः मध्वाः अग्रं दिविष्टिषो आयाहि सोमपीतरे स्पार्हः देव निगित्वाता इन्द्राः च वाजो इति येषां सोमानां पीतिम् अर्हचः युवां हि यन्ति इन्दावः निम्नम् आपाः न सध्याक् वायो इति इन्द्राः च शुष्मिणः स प्रथमं शपथः पति इति निगित्वन्ता नः ऊतरे आयातं सोमपीतरे याः वाहं सन्ति स्पृशाः नियुताः दाशुषे नरः अस्मेगिति ताः यज्ञवाहसः इन्द्रावायो इति निगच्छतम् विहिहोत्राः अभिईताः विपाः न राजाः अर्यः वायो इति आचन्द्रेण रथेन याहि सुतस्य पीतरे युवानः अशस्तीः निगित्वा न इन्द्रसारथिः अनो कृष्णे इति वसुतिति इति वसुतिति ये माते इति विश्वप्ते एषसा वहन्तो त्वहावनः युजाः युक्तासाः नवतिः नव वायो इति शतं हरिणां युवस्व पोष्यानाम् उत वहाते सहस्रिणः रथाः आयातोपाजासा इदं वाहम् आस्य हविः प्रजम् इन्द्रा बृहस्पति इति इत्थं मदाः च शस्यतेः अजं वाहं परिसिच्यतेः सोमाः इन्द्रा बृहस्पति इति चारुः मदा आज पीतरे आनः इन्द्रा बृहस्पति इति गृहम् इन्द्राः च गच्छतम् सोमपा सोमपीतरे अस्मेगिति इन्द्रा बृहस्पति इति रजं धत्तं शताग्निम् अश्वत्वन्तं सहस्रिणम् इन्द्रा बृहस्पति इति वजं सुते गेभिः हवामहे सोमम् इन्द्रा बृहस्पति इति पिबातं दाशुषाः गृहे मादरे एथां तत् ओकसा यः तस्तम्भ सहसा वीज्मः अन्तान् बृहस्पतिः त्रिसदस्थः रवेण तं प्रत्नासाः ऋषाजः दीध्यानाः पुरः विप्राः तिथिरे मन्द्र जिह्वं
धुन ईतरः स्वप्रकेतं मदन्तः बृहस्पते अभिजेनः तपस्रे प्रशन्तं सप्रम् अदब्धम् ऊर्वं बृहस्पते रक्षातात् अस्य ज्योतिं बृहस्पते जा परमा परावत् अतः आतहेरत स्पृशाः नीसेद्धो तुभ्यं खाताः अवताः अद्रिदुग्धाः मध्वाः श्चोतन्ति अपिताः विरप्शं बृहस्पतिः प्रथमं जायमानः महः ज्योतिषः परमे ओमन् सप्त आहस्यः तु जातः रवेण वि सप्त रश्मिः अधमत् तमांसि चक्वाता कनेन फलं रुरोज फलिगं रवेण बृहस्पतिः उत्सया आह हव्यसूदाः कनिक्रतत् वावाशतीः उत आचत् एव पित्रे विश्वदेवाज वृष्णे यज्ञैः विधेम नमसा हविभिः बृहस्पते स्वप्रजाः वीरवन्तः वजं स्याम पताजः रयीणां सह इत राजा प्रतिजन्यानि विश्वा शुष्मेन तस्थौ अभिवीर्येण बृहस्पतिं यः सुभ्रतं बिभर्ति वल्गु इति वन्दाते पूर्वभाजं सह इत क्षेति सुधीतः ओकासी स्वे तस्मै इळा पिन्वतेः विश्वदानीं तस्मै विशाः स्वजम् एव नमन्तेः यस्मिन् ब्रह्मा राजानि पूर्वाः येति अप्राति इतः जगति संधनानि प्रतिजन्यानि उत जासजन्या अवश्यवे यः वदीवः कृणोति ब्रह्मणे राजा तम् अवन्ति देवाः इन्द्राः च सोमं पिबतं बृहस्पते इन्द्राः च सोमं पिबतं बृहस्पते अस्मिन् यज्ञे मन्दसाना बृहन्वसो इति बृहन्वसो आवाहं विशन्तु इन्दावः आभुवाः अस्मेकिति रजं सर्ववीरं निगच्छतं बृहस्पते इन्द्रावर्धातं नः स च आसावां सुमतिः भूतो अस्मेकिति अविष्टं धिजाः जगृतं पुरं धीः ततस्तम् अर्यः वदशाम् अरातीः इदम् ऊङ्गिति इत्यत् हरिः ओम्।